कदापि जन्मर्षदिने तव प्रभो निमन्त्रित ज्ञाति वधू महीसुरा महानस ह त्वां सविदे निधाय सा महानसादौ ववृदे व्रजेश्वरी कदापि जन्मर्षदिने तव प्रभो निमन्त्रितज्ञातिवधू महीसुरा महानसस्त्वां सविदे निधाय सा महानसादौ ववृदे व्रजेश्वरी ततः भवद् त्राण नियुक्त बालका प्रभीति संक्रन्तन संकुलारवैः विमिश्रम् अश्रावि भवल् समीपतः परिस्फुटद् दारु चडचडारवः ततो भवत्राणनियुक्त बालका प्रभीति संक्रन्दन संकुलारवै विमिश्रमश्रावि भवल् समीपतः परिस्फुटद् दारु चडचडारवा ततः तद् आकर्णन संभ्रम श्रम प्रगम्भि वक्षोजभरा व्रजाङ्गनाः ततस्तदा कर्णन संभ्रम श्रम प्रगम्भि वक्षोजभरा व्रजाङ्गना भवन्तम् अन्तः ददृशुः समन्ततः विनिष्पदद् दारुमध्यगम् भवन्तमन्ददृशुः समन्ददो विनिष्पदद् दारुमध्यगम् ततस्तदा कर्णन संभ्रमश्रमा प्रगम्भि वक्षोजभरा व्रजाङ्गना भवन्तमन्ददृशुः समन्ददो विनिष्पदद् दारुमध्यगम् शिशोः अहो किम् अभूत् इति द्रुतम् शिशो अहो किम् अभूदिति द्रुतम् प्रधाव्य नन्तः पशुपाः च भूसुराः प्रधाव्यनन्द पशुपाश्च भूसुरा भवन्तम् आलोक्य यशोदया धृतम् भवन्तमालोक्य यशोदया धृतम् समाश्वसन् अश्रुजलार्द्रलोचनः अश्रुजलार्द्रलोचना शिशो अहो किम् अभूदिति द्रुतम् प्रधाव्यनन्दा पशुपाश्च भूसुरा भवन्तमालोक्य यशोदया धृतम् समाश्वसन् अश्रुजलार्द्रलोचना कस्कः नु कौदः कुद एषः विस्मयः विसङ्गडं यद् शकटं विपाडितम् कस्को नु कौदस्कुद एष विस्मयो विसङ्गडं यच्छकडं विपाडितम् न कारणं किञ्चित् इह इति ते
स्थिताः स्वनासिका दत्तकराः त्वद् इच्छगाः न कारणं किञ्चिदिहेदिदे स्थिता स्वनासिका दत्तकरास्त्वदिच्छगा कस्कोऽनुकौदस्कुद एष विस्मयो विसङ्गडं यच्छकडं विपाडितं न कारणं किञ्चिदिहेदिदे स्थिता स्वनासिका दत्तकरास्त्वदिच्छगा कुमारकस्य अस्य पयोदरार्तिनः प्ररोदने लोलपदाम्बुजाहदं कुमारकस्यास्य पयोदरार्तिना प्ररोदने लोलपदाम्बुजाहदं मया दृष्टम् अनः विपर्यगाद् इति ईशा ते पालक बालकाः जगुः मया दृष्टमनो विपर्यगाद् इतीश ते पालक बालका जगुः कुमारकस्यास्य पयोदरार्तिना प्ररोदने लोलपदाम्बुजाहदं मया दृष्टमनो विपर्यगाद् इदीशते पालक बालका जगुः भिया तदा किञ्चित् अजानताम् इदम् भिया तदा किञ्चिदजानतामिदं कुमारकाणाम् अतिदुर्घटं वचः कुमारकाणाम् अतिदुर्घटं वच भवद् प्रभावा विदुरैः इति ईरिदं भवत्प्रभावा विदुरै इदीरिदं मनाग इव आशङ्क्यत दृष्टपूतनैः मनाकिवाशङ्क्यत दृष्टपूतनैः भिया तदा किञ्चिदजानतामिदं कुमारकाणामतिदुर्घटं वचा भवत्प्रभावा विदुरै इदीरिदं मनाकिवाशङ्क्यत दृष्टपूतनैः प्रवालताम्रं किम् इदं पदं क्षतं सरोजरम्यौ नु करौ विरोजितौ प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौ नु करौ विरोजितौ इति प्रसर्पद करुणातरङ्गिताः त्वदङ्कम् आबस्पृशुः अङ्गनाजनाः इति प्रसर्पत् करुणातरङ्गिता त्वदङ्गमाबस्पृशु अङ्गनाजना प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौ नु करौ विरोजितौ इति प्रसर्पत् करुणातरङ्गिता त्वदङ्गमाबस्पृशु अङ्गनाजना अये सुदं देहि जगल्पदेः कृपातरङ्गपादात् परिपादम् अद्य मे अये सुदं देहि जगल्पदे कृपातरङ्गपादात् परिपादमद्य मे इति स्म संगृह्य पिता त्वदङ्गकं मुहुः श्लिष्यति जातकण्टकः
इति स्म सङ्गृह्य पिता त्वदङ्गगम् मुहुर्मुहुः श्लिष्यति जातकण्टकः अये सुदं देहि जगल्पदे कृपातरङ्गपातात् परिपादमध्यमे इति स्म सङ्गृह्य पिता त्वदङ्गगम् मुहुर्मुहुः श्लिष्यति जातकण्टकः अनोनिलीनः किल हन्तुम् आगतः सुरारिः एवं भवता विहिंसितः रजः अपि नो दृष्टम् अमुष्य तद् कथं सः शुद्धसत्त्वे त्वयि लीनवान् ध्रुवम् अनोनिलीन किल हन्तुमागता सुरारि एवं भवता विहिंसिता रजोऽपि नो दृष्टम् अमुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवम्